हरि ओम्। हरि ओम्। आम्। सर्वप्रथमं परिचयः। प्रथमं परिचयः। प्रथमं परिचय। परिचयः। आम्। मम नाम सतीशः। मम नाम सतीशः। आम्। मम नाम सतीशः। भवतः नाम किम्? भवतः नाम किम्? आम्। मम नाम सतीशः। भवतः नाम किम्? मम आम्। नाम सन्दीप। सन्दीपः। आम्। सन्दीप महोदय स्वागतम्। स्वागतं स्वागतं। मम नाम सतीशः। मम नाम सतीशः। आम्। विनायक महोदय। बिंदु। आम्। विनायक जी, भवतः नाम किम्? भवतः नाम किम्? आम्। मम नाम सतीशः। भवतः नाम किम्? मम नाम आम्। मम मम नाम नाम मामा एक सतीशा। ओहो, भवतः नाम सतीशः। मम मम नाम नाम सतीशः। भवतः नाम किम्? आम्। श्रीकांत महोदय, भवतः नाम किम्? मम नाम श्रीकांत। ओ, स्वागतं श्रीकांत महोदय, स्वागतं। मम नाम सतीशः। मम नाम सतीशः। आम्। रघुराम महोदय, भवतः नाम किम्? मम नाम रघुरामः। स्वागतं। स्वागतम्। मम नाम सतीशः। मम नाम सतीशः। किरण महोदय, भवतः नाम किम्? मम नाम किरणः। ओ, महान् सन्तोषः, स्वागतं। मम नाम सतीशः। भवतः नाम सन्दीप महोदय। मम नाम सतीशः। भवतः नाम किरण महोदय। मम नाम सतीशः। भवतः नाम रघुराम महोदय। मम आम्। मम नाम सतीशः। भवतः नाम किम्? भवतः। मम नाम सतीशः। भवत्याः नाम किम्? भवत्याः। आम्। निर्मला भगिनी। भवतः मम नाम निर्मला। उत्तमं। स्वागतं। नमस्ते, स्वागतं निर्मला भगिनी, स्वागतम्। आम्। भवतः नाम किम्? किरण महोदयः। भवत्याः नाम किम्? निर्मला भगिनी। आम्। तो भवतः, भवत्याः। भवतः नाम किम्? भवत्याः नाम किम्? या डिफरेंस जेंडर। यस। भवतः नाम किम्? मम नाम लक्ष्मणः। लक्ष्मण महोदय, स्वागतम्। आम्। भवतः नाम किम्? आम्। भवतः नाम पुरुषाः। भवत्याः नाम किम्? महिलाः अथवा बालिका, स्त्री। भवतः, भवत्याः। आम्। मम नाम महेश। उत्तमं। भवत्याः नाम निर्मला भगिनी। भवत्याः नाम निर्मला। भवतः, भवत्याः। आम्। मम नाम किम्? मम नाम भवतः नाम सतीश महोदय। उत्तमं, बहु सुन्दरं, स्वागतं। धन्यवादः। तो भवतः, भवत्याः। आम्। सतीशः, भवतः नाम सतीशः अथवा भवत्याः नाम सतीशः? भवतः नाम सतीश। भवतः नाम। धन्यवादः। भवत्याः नाम सतीशः न, भवत्याः नाम भवत्याः नाम निर्मला। स्त्रीलिंगं, निर्मला भगिनी, कुसुमा, राधा इत्यादिकं। किन्तु मम नाम तु सतीशः। भवतः नाम सतीशः। धन्यवादः। अग्रे इदानीं
आम् भवतः नाम भवत्याः नाम भवतः नाम किम् मनोहर महोदय भवतः नाम किम् मम नाम मनोहर गुरुजी धन्यवादः मैथिली भगिनी नमस्ते मम नाम मैथिली गुरुजी धन्यवादः भवत्याः नाम मैथिली उत्तमम् सर्वे भवतः नाम किम् आम् मम नाम सतीशः मम नाम मैथिली मैथिली मम नाम महेश कृपया सर्वे स्व परिचयं कुर्वन्तु अश्विन महोदय मम नाम अश्विन नटराजन उत्तमं संदीप महोदय मम नाम संदीप देशमुख उत्तमं अनन्तरं मनोहर जी मम नाम मनोहर गुरुजी उत्तमं श्रीकांत महोदय गुरुजी मम नाम श्रीकांत उत्तमं निर्मला भगिनी गुरुजी मम नाम निर्मला उत्तमं उत्तमं सुन्दरम् इदानीं प्रयत्नं कुर्मः संख्याः जानन्ति आम् एकम् द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश उत्तमम् आम् त्रीणि चत्वारि षट् सप्त नव दश उत्तमम् आम् पुनः त्रीणि पञ्च पञ्च षट् सप्त अष्ट नव दश त्रीणि एकं द्वे सप्त उत्तमम् इदानीं पुनः प्रयत्नं कुर्मः आम् द्वे उत्तमम् अष्ट चत्वारि सप्त दश पञ्च त्रीणि षट्
नव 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 षट् उत्तमं बहु उत्तमम् इदानीं समयः समयः अस्माकं जीवने बहु प्रधानविषयः अतः समयस्य मौल्यम् अत्यमूल्यं धनं नष्टं धनं सम्पादयितुं शक्यते किन्तु समयः नष्टः पुनः कदापि समयः न आगच्छति अतः समयस्य सदुपयोगः भवेत् अस्तु समयस्य पाठः कः समयः वादनम् एकवादनम् एकवादनम् द्विवादनम् त्रिवादनम् त्रिवादनम् पंचवादनम् षड्वादनम् सप्तवादनम् अष्टवादनम् नववादनम् दशवादनम् दशवादनम् उत्तमम् आम् कः समयः उत्तमम् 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 सप्तवादनम् इदानीं कः समयः पंचवादनम् उत्तमं पंचवादनम् कः समयः सन्दीप महोदय बहु उत्तमं षड्वादनम् इदानीं कः समयः मैथिली भगिनी उत्तमम् एकवादनम् त्रिवादनम् चतुर्वादनम् मनोहर महोदय उत्तमं चतुर्वादनम् पंचवादनम् षड्वादनम् सप्तवादनम् अष्टवादनम् नववादनम् दशवादनम् उत्तमं बहु सुन्दरं बहु धन्यवादः एकादशवादनम् and द्वादशवादनम् एकादशवादनम् अर्थात् 11 द्वादशवादनम् त्रयोदशवादनम् 13 त्रयोदशवादनम् रैल्वे स्टेशन अत्र नास्ति उत्तमं धन्यवादः इदानीं संस्कृते क्रियापदानि आङ्ग्लभाषां वर्ब्स् इति कथयन्ति वयं क्रियापदानि यथा खादति किं करोति खादति पिबति पिबति अनन्तरं पठति लिखति पठति लिखति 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 उत्तमं खादति फलं खादति फलं खादति
किं पिबति जलं जलं पिबति जलं पिबति किं पठति पुस्तकं पठति किं लिखति कथां लिखति उत्तमं कथां बालिका फलं खादति बालिका किं खादति उत्तमं बालिका फलं खादति बालकः किं पिबति बालकः जलं पिबति संदीप महोदय किं पिबति अहं जलं पिबति आम् संदीप महोदयः जलं पिबति उष्णजलं पिबति अथवा शीतलजलं पिबति उष्णजलं पिबति जनवरी फेब्रुवरी बहु शैत्यं शीतलजलं न उष्णजलं उष्णजलं पिबति मैथिली भगिनी किं खादति फलं खादति ओहो फलं खादति रोटिकां खादतु उत्तमम् उत्तमम् आम् बालकः किं पठति बालकः पुस्तकं पठति मनोहर महोदय किं पठति मनोहर पुस्तकं पठति गुरुजी ओहो पुस्तकं पठति किं पुस्तकं कथा पुस्तकम् अथवा श्लोकं कथा पुस्तकं ओ चन्दमामा कथा पुस्तकं पठति उत्तमं धन्यवादः बालिका लिखति किं लिखति कथा लिखति महेश महोदय किं लिखति कथां लिखति ओ महेश महोदय कथां लिखति ओ महेश महोदय स्वचरितं लिखति स्व आत्मचरितं द ग्रेट महेश इति पुस्तकस्य नाम रामायणं लिखति आधुनिक वाल्मीकि उत्तमम् उत्तमं पठति किं करोति पठति पुस्तकं पठति बालकः पुस्तकं पठति पठति अहम् उदाहरणार्थम् अहं सतीशः अहं जलं पिबामि अहं फलरसं पिबामि किं पिबामि अहं फलरसं पिबामि अहं कदाचित् पिबामि अहं कदाचित् क्षीरं पिबामि क्षीरम् अर्थात् मिल्क् दुग्धम् उत्तमम् अहं कदाचित् क्षीरं पिबामि अहं कदाचित् जलं पिबामि कदाचित् उष्णजलं पिबामि अहं पिबामि अहं पठामि अहं लिखामि लक्ष्मण महोदय भवान् किं करोति अहं पुस्तकं पठामि वाह उत्तमं सुन्दरं निर्मला भगिनी भवती किं करोति अहं पुस्तकं पठामि सुन्दरं मैथिली भगिनी भवती किं पिबति किं पिबति भवती उष्णजलं पिबामि उत्तमम् उष्णजलं पिबामि अहं लिखामि अहं सुभाषितं लिखामि
अहम सुभाषितं लिखामि। हाँ डन महोदय, भवान किम लिखति? नमस्ते। अहं श्लोकं लिखामि। सुंदरम, उत्तमम्। अनन्तरं कण्णन् महोदय। हरि ओम्। हरि ओम्। भवान किम लिखति? अहं पुस्तकं लिखति। अहं पुस्तकं लिखति अथवा अहं पुस्तकं लिखामि? अहं पुस्तकं लिखामि। उत्तमं, सुन्दरम्। अहं पुस्तकं लिखामि, अतीव उत्तमम्। अहं पठामि, अहं संस्कृतं पठामि, अहं संस्कृतं पठामि। उत्तमम्। लिखति, कथां लिखति। अहं लिखामि, अहं संस्कृतं लिखामि। अहं किं लिखामि? अहं संस्कृतं लिखामि। बालकः पठति, बालिका पठति, अहं पठामि, अहं पठामि। बालकः लिखति, बालिका लिखति, अहं लिखामि। उत्तमम्, अहं लिखामि। बालकः खादति, बालिका खादति, अहं खादामि, अहं खादामि। बालकः पिबति, बालकः पिबति, बालिका पिबति, बालिका पिबति, अहं पिबामि, अहं पिबामि। उत्तमं, बहु सुन्दरम्। इदानीं बालकः किं पठति? बालकः पुस्तकं पठति, बालकः पुस्तकं पठति। बालिका किं लिखति? श्रीकांत महोदय, बालिका किं लिखति? बालिका कथं लिखति? कथां लिखति। उत्तमं। बालिका किं खादति? महेश महोदय। बालिका फलं खादति। ओहो, बालिका फलं खादति। उत्तमम्। बालकः किं पिबति? बालकः जलं पिबति। बालकः जलं पिबति। उत्तमम्, उत्तमम्। इदानीं अहं उपनेत्रम्, उपनेत्रम्, उपनेत्रम्। किम्? उपनेत्रम्, नेत्रम्, उपनेत्रम्। आम्, उपनेत्रम्, उपनेत्रम् अस्ति। किम् अस्ति? उपनेत्रम् अस्ति। उपनेत्रम् अस्ति, उपनेत्रं नास्ति, उपनेत्रं नास्ति। आम्, लेखनी, लेखनी, लेखनी अस्ति, लेखनी, लेखनी अस्ति, लेखनी नास्ति। Guruji, can you please slow down? I'm not able to catch up. उपनेत्रम्, किम्? उपनेत्रम्, उपनेत्रम्, उपनेत्रम् अस्ति, उपनेत्रम् अस्ति, अस्ति, उपनेत्रम्
नास्ति नास्ति उपनेत्रं नास्ति बुद्धिः बुद्धिः अस्ति वा नास्ति आम् निर्मला भगिनी बुद्धिः अस्ति अस्ति किंचित अस्ति किंचित अधिकं न अस्ति अथवा नास्ति बस अस्ति आम् अनन्तरं विनायक महोदय बलं बलम् अस्ति नास्ति विनायक महोदय बलम बलम अस्तु कण्णन् महोदय भवतः बलम् अस्ति आहो बलम् अस्ति बलम् अस्ति बलम् बलम् अस्ति बुद्धिः अस्ति भयं भयं नास्ति भयं नास्ति भयं नास्ति बलम् अस्ति बलम् अस्ति डन् महोदय हरि ओम् बलं बलं शक्तिः बलम् अस्ति नास्ति अस्ति बलम् अस्ति बलम् अस्ति उत्तमं भयं भयं भयम् अस्ति या भयं नास्ति भयं नास्ति भयं नास्ति बलम् अस्ति भयं नास्ति उत्तमम् अस्तु इदानीं किञ्चित् भगवद्गीता श्लोकं पश्यामः भगवद्गीता अस्माकं सनातन धर्मस्य बहु मूलग्रन्थः श्रेष्ठग्रन्थः श्लोकं पठतु कः पठति मैथिली भगिनी भवती श्लोकं पठतु कृपया Yeah. Can you read the shloka, Maithili Bhagini? Okay. Anantaram Shrikant Mahoday. No Arjuna Ate जिक्षा सुर यादो जानी च भरत हर्ष अहम गुरुजी ध्वनि नास्ति इदानीं ध्वनि अस्ति धन्यवादः चतुर्विधा भजन्ते जनाः सुकृतिनो अर्जुन आर्तो जिज्ञासु अर्थार्थी ज्ञानी च भरतर्षभ भरतर्षभ
is adjective of Arjuna, right? So, hey Bharatarshava, Arjuna, Chaturvidhaha Janaha Mam Bhajante. So, Arjuna. So, Mam Chaturvidha Janaha. You know, 4 kinds of people worship me. कीदृश जनाः आर्तः आर्तः अर्थात yes, the one who desires wealth. अथवा जिज्ञासुः जिज्ञासुः अर्थात आर्तः अर्थात यह बाधाम अनुभवति, one who suffering. जिज्ञासु अर्थात one who wants to know the eternal truth, जो तथ्य को जानने के लिए जो प्रयत्न करता है, मतलब जिसमें वो जिज्ञासा है, वो जिज्ञासु कहलाता है. तो जिज्ञासु and also अर्थार्थी, one who desires wealth, and also ज्ञानी. These 4 kinds of people worship me. हाँ. अनन्तरम् अर्जुन एते चतुर्विधाः जनाः मां भजन्ते सुकृतिनः. अर्थः जिज्ञासु, अर्थार्थी, ज्ञानी. यस. किरण महोदय, किरण जी. अथवा महेश महोदय. महेश जी. चतुर्विधा भजन्ते माम जनाः सुकृतिनोर्जुन आर्तो जिज्ञासु अर्थार्थी ज्ञानी च भरतर्षभ. उत्तम किरण महोदय. नाउ महेश महोदय, कैन यू एक्सप्लेन? महेश जी. Shrikant Mahoday. There are 4 kinds of people worship God, Krishna. Okay. One who is suffering, and one who want to know the eternal truth, and other one who want wealth, and the 4th one is who want to know jnana, who want to know the jnana. Yeah. So evam chaturvidaah janaah. भवान कुत्र अस्ति श्रीकांत जी? भवान कुत्र, भवतः स्थानं? भवान किम आर्तः या जिज्ञासु या अर्थार्थी? जिज्ञासः. उत्तमं, जिज्ञासु. अश्विन महोदय, भवतः स्थानं आर्तः या जिज्ञासु या अर्थार्थी या ज्ञानी? उत्तमम्. अहं तु न आर्तः न अर्थार्थी. You know अर्थार्थी? One not able to understand. अर्थार्थी अर्थात one who desires wealth. हाँ, अगर आपके पास पैसे हैं तो लोग पूछते हैं आप कैसे हैं. अतः अहम तो अर्थार्थी जिज्ञासु. अहम ज्ञानी तो न, जिज्ञासु and अर्थार्थी. किंतु अहम न सफरिंग. अहम अर्थः न, केवलं जिज्ञासु अर्थार्थी. अहम. उत्तमं, धन्यवादः. इदानीं संस्कृते उत्तम सुभाषितानि सन्ति. सुभाषितं. कः अर्थः? गुड सेइंग. उत्तम वाक्यं. सुभाषितं, सुन्दरं वाक्यं. अहम् एकं सुभाषितं पाठयामि. न चोरहार्यं न च राजहार्यं न भ्रातृभाज्यं न च भारकारी व्यये कृते वर्धत एव नित्यं विद्याधनं सर्वधन प्रधानम. So
So till now we were talking about wealth. So this Subhashitam also related to that wealth. But what kind of wealth it is? Let us discuss. Na chora haryam. Chora arthat? Thief. Thief. Na chora haryam. The thief cannot steal this wealth. Na cha raja haryam. Even king cannot. King cannot steal. What? Take away. He can't take even. Na bhratru bhajyam. Brothers, It cannot be divided among By brothers. relative. Yeah, Brothers. Bharat. And also, not a Bharakari. It's not too heavy to carry. Yeah. Vyaye krite. Even though you spend this now, again it will become more and more. It increases. There, Anantaram, Vardhata eva nityam vidyadhanam. So now we are talking about the wealth. Vidya, knowledge. Sarvadhana pradhanam. It's the most important. Vidyadhanam sarvadhana pradhanam. Yeah. Vidyadhanam. Sarvadhana Pradhan. Sarvadhana pradhanam. Guruji Mahoday. Nachorahar. Yes.